मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनि व्रजेन्द्रभानुनन्दिनि व्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अशोकवृक्षवल्लरे वितानमण्डपस्थिते प्रवालवालपल्लव प्रभारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अनङ्गरङ्गमङ्गलप्रसङ्गभङ्गुरभ्रुवां सविभ्रमं ससम्भ्रमं दृगन्तबाणपातने निरन्तरं वशीकृता प्रतीतिनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम्। तडित्सुवर्णचम्पकप्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चरचकोरशावलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम्। मदोन्मदाति यौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अशेषहावभावधीरहीरहारभूषिते प्रभूतशातकुम्भकुम्भकुम्भिकुम्भसूतनी प्रशस्तमण्डहास्यचूर्णपूर्णसौख्यसागरे कदा करिष्यसि मां कृपाकटाक्षभाजनम्। मृणालवालवल्लरी तरङ्गरङ्गदोलते लताग्रलास्यलोलनीललोचनावलोकने ललाल्लुलन्मिलन्मनोज्ञमुग्धमोहनाश्रिते कदा करिष्यसि मां कृपाकटाक्षभाजनम्। सुवर्णमालिकाञ्चित त्रिरेककम्पुकण्ठगे त्रिसूत्रमङ्गलीगुण त्रिरत्नदीप्तिदीदिति सलोलनीलकुन्तल प्रसूनगुच्छगुम्फिते कदा करिष्यसि मां कृपाकटाक्षभाजनम्। नितम्बबिम्बलम्बमानपुष्पमेखलागुणे प्रशस्तरत्नकिङ्किणी कलापमध्यमञ्जुले करीन्द्रशुण्डदण्डिकावरोहसौभगोरुके कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अनेकमन्त्रनादमञ्जुनूपुरारवस्कल समाजराजहंसवंशनिक्वनातिगौरवे विलोलहेमवल्लरी विडम्बिचारुचङ्क्रमे कदा करिष्यसि मां कृपाकटाक्षभाजनम्।
अनन्तकोटिविष्णुलोकनम्रपद्मजार्चिते हिमाद्रिजपुलोमजा विरिञ्चजा वरप्रदे अपार सिद्धिरिद्धिदिग्धसत्पदाङ्गुलीनखे कदा करिष्यसि मां कृपाकटाक्षभाजनम्। मखेश्वरी क्रियेश्वरी स्वदेश्वरी सुरेश्वरी त्रिवेदभारतीश्वरी प्रमाणशासनेश्वरी रमेश्वरी शमेश्वरी प्रमोदकाननेश्वरी व्रजेश्वरी व्रजाधिपे श्रीराधिके नमोऽस्तुते। इतीममद्भुतं स्तवं निशम्य भानुनन्दिनी करोति सन्ततं जनं कृपाकटाक्षभाजनम्। भवेत् तदेव सञ्चिता त्रिरूपकर्मनाशनं लभेत् तदा व्रजेन्द्रसूनुमण्डलप्रवेशनम्। राकायां च सिताष्टम्यां दशम्यां च विशुद्धधी एकादश्यां त्रयोदश्यां यः पठेत् साधकः सुदृढे यं यं कामयते कामं तं तमाप्नोति साधकः राधा कृपा कटाक्षेन भक्ति स्यात् प्रेमलक्षणा। उरुधग्ने नाभिधग्ने हृद्धग्ने कण्ठधग्नके राधा कुण्डजले स्थिता यः पठेत् साधकः शतम्। तस्य सर्वार्थसिद्धिः स्यात् वाक्सामर्थ्यं तथा लभेत् ऐश्वर्यं च लभेत् साक्षात् दृशा पश्यति राधिका। तेन स तत्क्षणार्धेव तुष्टदत्ते महावरम् येन पश्यति नेत्राभ्यां तत्प्रियं श्यामसुन्दरम्। नित्यलीलाप्रवेशं च ददाति श्रीव्रजाधिपः अथ परतरं प्रार्थ्यं वैष्णवस्य न विद्यते। इति श्रीमद्ऊर्ध्वाम्नाये श्रीराधिकायाः कृपाकटाक्षस्तोत्रं सम्पूर्णम्।